वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवद्भ्यः स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां सहायकाचार्यरूपेण व्याकरण विभागे कार्यं करोमि। अद्य भवतां पुरतः परमलघुमञ्जूषा इति ग्रन्थः कश्चन वर्तते भवतां पाठ्यक्रमे। तस्य ग्रन्थस्य अयं प्रथमः पाठः भवति अद्य। तस्मिन् पाठे मङ्गलपद्यविचारः स्फोटपरिचयश्च अद्य मया भवतां पुरतः उपस्थाप्यते। अत्र पाठ्यांशतत्त्वानि भवन्ति अनुबन्धचतुष्टयं, यतः मंगलपद्ये अनुबन्धचतुष्टयस्यापि विवरणं क्रियते। ततः ग्रन्थपरिचयः, यतः अयं प्रथमः पाठः भवति भवताम् अस्य ग्रन्थस्य, तस्मात् परमलघुमञ्जूषा इति ग्रन्थस्य वैशिष्ट्यम् इत्यादिकं सर्वमपि ग्रन्थपरिचयनामके प्रघट्टे प्रस्तौमि। ततः स्फोटसामान्यपरिचयः इत्येतावता पाठ्यांशतत्त्वानि वर्तन्ते। एतत् सर्वम् अधिकृत्य भवतां पुरतः विषयारम्भं करोमि। अधुना प्रथमपाठः आरभ्यते। तत्र संस्कृत व्याकरण परंपरायां व्याकरण मनीषिभिः ग्रंथप्रणयनं द्विविधं कृतं वर्तते। प्रक्रिया ग्रंथरूपमेकम्, आर्थिक ग्रंथरूपम् अपरञ्च। प्रक्रिया ग्रंथेषु शब्दानां निष्पत्ति विषये विचारः प्रवर्तते। प्रक्रिया कौमुदी, सिद्धांत कौमुदी, लघु सिद्धांत कौमुदी इत्यादयो ग्रंथाः प्रक्रिया विषये प्रसिद्धाः। आर्थिक ग्रंथेषु तु दार्शनिक विषयाणां प्रतिपादनं क्रियते, यथा शक्ति विचारः, धात्वर्थ विचारः, सुबर्थ विचारः, स्फोट विचारः इत्यादयः। ये च विषयाः न्याय मीमांसादि दर्शनांतर ग्रंथेष्वपि बहुधा समालोच्यन्ते। तेषां विषये मतमतान्तराणि समीक्ष्य स्वीय शास्त्रीय सिद्धान्तः प्रतिपाद्यते एषु ग्रंथेषु। एते च ग्रंथाः नव्यन्यायशैल्यां प्रणीताः सन्ति। न्यायशास्त्रे व्युत्पत्तिवादः, शब्दशक्ति प्रकाशिका, मीमांसाशास्त्रे च भाट्टरहस्यादि ग्रंथाः प्रसिद्धाः, यत्र एते विषयाः सम्यक् विचारिताः। व्याकरणशास्त्रे कौण्डभट्टप्रणीत वैयाकरणभूषणसारः, नागेशभट्टकृत सिद्धांत लघुमञ्जूषा, परमलघुमञ्जूषा इत्यादयो ग्रंथाः सुप्रसिद्धाः। यत्र एते विषयाः तत्तद्ग्रन्थकारेण यथामति प्रपञ्चिताः। तत्रापि परमलघुमञ्जूषा नामके ग्रंथे व्याकरणशास्त्रे प्रवर्तमानाः आर्थिकविचाराः स्वशास्त्रसिद्धान्तानुगुणं संक्षेपेण प्रतिपादिताः। अतएव वैयाकरणसिद्धान्तानाम् इयमतीव लघ्वी मञ्जूषा परमलघुमञ्जूषा इति स्वनाम सार्थकयति। अनया रीत्या व्याकरणशास्त्र परंपरायां प्रक्रिया ग्रंथाः, आर्थिक ग्रंथाश्च वर्तन्ते इति भवद्भिः ज्ञातम्। तत्र परमलघुमञ्जूषा इति कश्चन ग्रन्थः यः भवतां पाठ्यक्रमे वर्तते, तत्र किमस्ति, किं प्रतिपादितम् इत्येतत् सर्वं मङ्गलपद्यविचारे वयं ज्ञास्यामः। अधुना मङ्गलपद्यविचारः भवतां पुरतः प्रस्तूयते। तत्र मंगलाचरणे प्रमाणम् आदौ इति चिन्तनीयम्।
किं प्रमाणम् अत्र मङ्गलाचरणे? यथा लोके कस्यापि कार्यस्य आरम्भात् प्राक् तस्य निर्विघ्नतया पूर्णतायै अस्माभिः मङ्गलकामना क्रियते। तद्वत् शास्त्रेष्वपि कस्यापि ग्रन्थस्य रचनायाः प्राग् आरभ्यमानं कार्यमिदं निर्विघ्नं परिसमाप्तिं गच्छेत् इति धिया प्रायः सर्वेपि ग्रन्थकाराः तत्तद्ग्रन्थेषु मङ्गलम् आचरन्ति। तत्र समाप्तिकामो मङ्गलमाचरेत् इति श्रुतिः एवमेव ओम मंगलादिनी मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते वीरपुरुषाणि भवन्ति आयुष्मत्पुरुषाणि च अध्येतारश्च वृद्धियुक्ता यथा स्युः इति महाभाष्योक्तिश्च प्रमाणम्। एवञ्च मंगलाचरणे एतत् श्रुतिद्वयं प्रमाणं भवति इति आयातम्। एवं सत्स्वपि प्रमाणेषु किमर्थं लेखनरूपमेव मङ्गलम् आचर्यते इति प्रश्नः आयाति। एवञ्च एतादृशप्रमाणेषु सत्सु अपि लेखनरूपमेव मङ्गलम् आचरणीयमिति प्रश्ने समाधानम् एवम् उच्यते। मनसि यद्यपि मङ्गलं कर्तुं शक्यते तथापि शिष्यशिक्षायै मच्शिष्याः अपि एवं मङ्गलम् आचरेयुः मच्शिष्याः अपि एवं कुर्युः इति धिया लेखनरूपं मङ्गलं विधीयते ग्रन्थकारैः। अनया परम्परायाः निर्वाहः भवति इत्यर्थः। तस्मादत्रापि ग्रन्थे प्रारिप्सितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्तये शिष्यशिक्षायै च ग्रन्थकारः स्वेष्टदेवता नमस्काररूपं मङ्गलम् आचरति। शिवं नत्वा हि नागेशेन अनिन्द्या परमालघुः वैयाकरणसिद्धान्तमञ्जुशेषा विरच्यते इति अयं मङ्गलश्लोकः अत्र वर्तते। तत्र मङ्गलपद्यस्य अयमर्थः भवति यत् शिवभट्टस्य सतीदेव्याश्च सुतेन नागेशभट्टनामकग्रन्थकारेण भगवतः शिवस्य नमस्कारं कृत्वा अनिन्द्या इत्युक्ते दोषरहिता परमा नाम अत्यन्तं लघुः लघ्वी आकारेण स्वल्पपरिमाणा एषा बुद्धिविषयत्वेन विद्यमाना वैयाकरणसिद्धान्तमञ्जुषा नाम्नी कृतिः विरच्यते प्रणीयते इत्यर्थः। अत्र ग्रन्थकर्ता इष्टदेवतात्वेन शिवस्य नमस्कारं विदधाति। यतः शिवो नाम महेश्वरः। शिवप्रसादात् लब्धानि सूत्राणि यानि माहेश्वरसूत्राणि इति कथ्यन्ते तान्याश्रित्यैव पाणिनिव्याकरणस्य आविर्भावः जातः इति सर्वैः ज्ञायते। एवञ्च व्याकरणप्रवर्तकस्य महेश्वरस्य आराधनया सर्वोऽपि यत्नः साफल्यम् अवश्यं प्राप्स्यति इति कृत्वा शिवस्य नमस्काररूपं मङ्गलमिदं शिवं नत्वा हि नागेशेन इत्यादि। अत्र अयं संशयः भवति। तत्र धर्मशास्त्रे आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यकलत्रयोः इति स्मृतिवचनानुसारेण श्रेयस्कामः पुरुषः स्वस्य नाम आत्मनः गुरोः अतीव कृपणस्य ज्येष्ठपुत्रस्य स्वकलत्रस्य च नामग्रहणं न कुर्यात् इति निषेधे सत्यपि ग्रन्थकारः कथमत्र स्वनामग्रहणं करोति इति चेत् उच्यते अस्ति किञ्चित् पूर्वोक्तनिषेधस्य अपवादभूतवचनं तत्रैव धर्मशास्त्रे। तथा हि श्राद्धे विवाहे संकल्पे तथा आपत्कलादिषु क्वचित् पुनः कथयामि श्राद्धे विवाहे संकल्पेथ आपत्कालादिषु क्वचित् स्वनामग्रहणं कुर्वन्
श्रेयस्कामोप्यदोषभाक् इति। अर्थात् ज्ञायते यत् अनेन वचनेन श्राद्धे, विवाहे, संकल्पे, आपत्काले च आदिपदेन अत्र प्रतिज्ञादिसमये च क्वचित् स्वनामग्रहणमपि न दोषाय इति। तेन ग्रन्थरचनाप्रसङ्गे ग्रन्थलेखनरूपप्रतिज्ञायाः सत्त्वात् नामग्रहणरूपदोषः न। अनया रीत्या तत्र शिवं नत्वा हि नागेशेन इत्यादि मंगलश्लोके ग्रंथकारः नागेशः स्वस्य नामग्रहणं करोति, तच्च धर्मशास्त्रविरुद्धम् इति कृत्वा शंका उत्थापिता। पुनः तत्र च शंकाबीजं भवति आत्मनामगुरोर्नाम नामातिकृपणस्य च इत्यादिकम्। तस्य अपवादभूतवचनं श्राद्धे, विवाहे, संकल्पे अथ आपत्कालादिषु क्वचित् इत्यादिना तत्र आदिपदेन प्रतिज्ञादिकं स्वीकृत्य ग्रंथरचना अपि प्रतिज्ञा समतुल्यं कार्यमिति कृत्वा तत्र नामग्रहणरूपदोषः न भवति इति प्रतिपादितम्। अधुना परमलघुमञ्जुषा ग्रन्थः तद्वैशिष्ट्यं च कथं व्याकरणशास्त्रे इति प्रतिपाद्यते। वैयाकरणसिद्धान्तमञ्जुषा इति रच्यमानग्रन्थस्य नाम। तच्च मंगलश्लोके एव उक्तं वैयाकरणसिद्धान्तमञ्जुषैषा विरच्यते। अनिन्द्या, परमा, लघुः इति तस्य विशेषणानि। अनिन्द्या, परमा, लघु इत्यादिकं पूर्वार्धे उक्तम्। एतानि तस्य विशेषणानि भवन्ति। अनिन्द्या इत्यनेन अस्याः ग्रन्थकृतेः दोषराहित्यं सूचितम्। यतः अस्मिन् ग्रन्थे ये व्याकरणशास्त्रीयाः सिद्धान्ताः प्रतिपादयिष्यन्ते ते पूर्णतया सद्युक्तिपूर्वकाः, अखण्डनीयाः, सर्वैः अङ्गीकरणीयाश्च। तस्मात् तेषाम् अनिन्द्यत्वेन इयं ग्रन्थकृतिरपि अनिन्द्या इत्यभिप्रायः। एवमेव लघु इत्यनेन आकारेण स्वल्पा इति सूचयति। परमा इति लघु इत्यस्य विशेषणं। तेन अतीव स्वल्पाकारिका इयं कृतिरिति ज्ञायते। स्वल्पशब्देषु महतोपि सिद्धान्तस्य प्रतिपादनेन परमलघ्वीयं कृतिः। यद्यपि अत्र विद्यमानाः सिद्धान्ताः अन्यत्र ग्रन्थेषु विस्तरेण प्रतिपादिताः, तथापि लघुना प्रयासेन संक्षेपेण च परमसिद्धान्तोपस्थापने सामर्थ्यादस्याः वैशिष्ट्यम्। अतएव अस्य ग्रन्थस्य अन्येषां ग्रन्थानां सत्वे न गतार्थता। अत्र इदं विचारणीयं यदेष वैयाकरणसिद्धान्तमञ्जुषैषा विरच्यते इति मंगलपद्यवाक्ये ग्रन्थरचनातः प्रागेव ग्रन्थस्य अविद्यमानेपि एषा इति समीपवर्तित्वेन निर्देशः कथम् उपपद्यते? यतो हि समीपवर्तित्वेन निर्देशः पुरतः विद्यमानस्यैव पदार्थस्य कर्तुं शक्यते। एतावता अयं ग्रन्थस्तु न सिद्धः। तर्हि कथं ग्रन्थकारेण एषा वैयाकरणसिद्धान्तमञ्जुषा विरच्यते इत्युक्तम् इति चेत्, यद्यपि सम्प्रति ग्रन्थः नैव सिद्धः, तथापि ग्रन्थकर्तुः बुद्धिविषयः सः। अस्य अयमभिप्रायः यद् ग्रन्थकारस्य बुद्धौ पूर्वमेव ग्रन्थस्य स्वरूपं निश्चितमासीत्, नाम अनया रीत्या मया ग्रन्थप्रणयनं करिष्यते, अत्र एते विषयाः अनेन क्रमेण भविष्यन्ति इत्यादिकं सर्वं तस्य बुद्धौ आसीत् इति कृत्वा बुद्धिस्तत्वेन, नाम ग्रन्थकारपक्षे कथयामश्चेत् मम बुद्धिविषयत्वेन सिद्धः ग्रन्थः मया विरच्यते इति प्रतिज्ञां करोति ग्रन्थकारः।
विरच्यते इति लट्लकारप्रयोगस्तु वर्तमानसामीप्ये वर्तमानवद्वा इति सूत्रेण वर्तमानकालसमीपे भविष्यति सिद्ध्यति। अनया रीत्या बुद्धिस्थविषयत्वेन अयं ग्रन्थः सिद्धः, तस्य एषा इति समीपवर्तित्वेन निर्देशोऽपि उपपन्नः। ततः वैयाकरणसिद्धान्तमञ्जुषा इति खलु अस्य नाम ग्रन्थस्य। तत्र व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति व्याकरणं। तत्र सम्पूर्णस्य वैयाकरणसिद्धान्तमञ्जुषा इति पदस्य अधुना अस्माभिः पृथक् कृत्य अर्थः उच्यते। कथं सम्भूय अयं विशिष्टः अर्थः आगच्छति इति अनया रीत्या भवद्भिः ज्ञास्यते प्रतिपाद्यमानरीत्या। व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति व्याकरणं। व्याकरणम् अधीयते विदन्ति वा वैयाकरणाः। तेषां वैयाकरणानां सिद्धान्ताः, सिद्धान्तो नाम अन्ते सिद्धः सिद्धान्तः। एवञ्च तेषां वैयाकरणानां सिद्धान्ताः वैयाकरणसिद्धान्ताः, षष्ठीसमासः अत्रापि। तेषां वैयाकरणसिद्धान्तानां मञ्जुषा पेटिका, षष्ठीसमासः। वैयाकरणसिद्धान्तानां मञ्जुषा पेटिका वैयाकरणसिद्धान्तमञ्जुषा इति सम्पन्नम्। अर्थात् वैयाकरणसम्मतसिद्धान्तरूपरत्नानि यस्यां कृतौ संरक्षितानि पेटिकायामिव सा कृतिः वैयाकरणसिद्धान्तमञ्जुषा इत्याख्या प्रसिद्धा। तस्याश्च मञ्जुषायाः अतीव लघुस्वरूपात्मिका कृतिरीयं। परमलघु इति विशेषणेन ज्ञायते यत् सिद्धान्तलघुमञ्जुषा, सिद्धान्तमञ्जुषा इत्यादि ग्रन्थाः अपि एतत् कर्तृका एव। यथा नागेशभट्टकृत लघुशब्देन्दुशेखर नाम ग्रन्थस्य बृहद्रूपग्रन्थोऽपि भवति बृहत्शब्देन्दुशेखर इति, तद्वत् परमलघुमञ्जुषा इति कृत्वा सिद्धान्तलघुमञ्जुषा, लघुमञ्जुषा इति अन्ये ये ग्रन्थाः सन्ति तेऽपि नागेशभट्टस्यैव इति ज्ञातव्यम्। अत्र मङ्गलाचरणे अनुबन्धचतुष्टयमपि निर्दिष्टं भवति। किं तत् अनुबन्धचतुष्टयं नाम इति प्रतिपादयामि। तत्र अनुबन्धचतुष्टयं नाम अध्येतॄणाम् अध्ययनप्रवृत्तौ प्रयोजकम्। अनुबन्धचतुष्टयम् अध्येतॄणाम् अध्ययनप्रवृत्तौ प्रयोजकम्। समाप्तिकामनया कृतेन मङ्गलेन अनुबन्धचतुष्टयमपि यदि सूचितं तर्हि तन्मङ्गलं प्रशस्तं मन्यते। तदनुबन्धचतुष्टयं किमिति अनेन पद्येन स्पष्टं भवति। तथा हि विषयश्चाधिकारी च सम्बन्धश्च प्रयोजनम् अनुबन्धं विना ग्रन्थे मङ्गलं नैव शस्यते इति। एवञ्च अनेन पद्येन इदं ज्ञातं यद् विषयसम्बन्ध अधिकारी प्रयोजनभेदाद् अनुबन्धः चतुर्विधः भवति। प्रकृते अस्य समन्वयं पश्यामः। अत्र वैयाकरणसिद्धान्ताः विषयाः, तत्सिद्धान्तज्ञानं प्रयोजनं, ग्रन्थप्रतिपाद्यार्थविषयकज्ञानधारणशक्त जिज्ञासुः अधिकारी, प्रतिपाद्यप्रतिपादकभावश्च सम्बन्धः इति अनया रीत्या अनुबन्धचतुष्टयमपि मङ्गलाचरणे मङ्गलश्लोके समन्वितमिति सर्वं सुस्थं। तस्मादिदं मङ्गलं प्रशस्तम् इति। अधुना स्फोटपरिचयः भवतां पुरतः आरभ्यते। अस्मिन् परमलघुमञ्जुषाख्ये ग्रन्थे प्रथमं प्रकरणं भवति शक्तिनिरूपणम्। तत्र आदौ ग्रन्थकारः स्फोटविषयकनिरूपणं सामान्येन करोति। यद्यपि स्फोटविषये स्फोटनिरूपणाख्ये पृथक् प्रकरणे विस्तरेण वैयाकरणसिद्धान्तः प्रतिपादयिष्यते, तथापि अस्मिन् प्रकरणे किमर्थं स्फोटस्य प्रस्तावं करोति ग्रन्थकारः इत्ययं प्रश्नः मनसि उदेति। अत्र प्रश्नस्य समाधानम् एवं
व्याकरणं नाम शब्दानुशासनम्। यथा भाष्ये उक्तं खलु अथ शब्दानुशासनम् इति, तत्र व्याकरणं नाम शब्दानुशासनं। कोऽसौ शब्दः नाम इति जिज्ञासायां भगवान् पतञ्जलिः महाभाष्ये इत्थं वर्णयति, अथ गौरित्यत्र कः शब्दः इति प्रश्नम् उद्भाव्य सिद्धान्ततया येनोच्चारितेन सास्नालाङ्गुल ककुदखुर विषाणिनां संप्रत्ययो भवति स शब्दः इति समादधाति। इदञ्च समाधानं स्फोटात्मकः शब्दः इति पक्षे। भाष्ये यद्यपि प्रतीत पदार्थको लोके ध्वनि शब्दः इत्युच्यते इति समाधाय ध्वन्यात्मकः शब्दः इति अपरोपि पक्षः स्वीकृतः, तथापि ध्वनिः अनित्यः, सावयवः, अर्थाभिव्यक्तौ अक्षमः, स तु स्फोटाभिव्यञ्जकः, स्फोटस्तु ध्वन्यभिव्यक्तः अर्थाभिव्यक्तिमूलकः। अयमेव स्फोटात्मकः शब्दः वृत्त्याश्रयः। तस्मात् अस्य स्फोटात्मकस्य शब्दस्य वृत्त्याश्रयत्वात् प्रथमं प्रस्तावः ग्रन्थे। ग्रन्थे नाम ग्रन्थस्य प्रथमप्रकरणे शक्तिनिरूपणात्मके। स्फुटति अर्थः अस्मादिति स्फोटः। स्फुट्यते अभिव्यज्यते वर्णैः इति वा स्फोटः इति व्युत्पत्त्या यस्माद् अर्थाभिव्यक्तिः ज्ञाता भवति सः स्फोटशब्दवाच्यः इति। अत्र इदं संक्षेपेण ज्ञातव्यं यत् शब्दानित्यतावादिनः नैयायिकाः वैखर्या एव वाचकत्वम् अङ्गीकुर्वन्ति। नैयायिकानां मते शब्दाः अनित्याः, तस्मात् ते शब्दानित्यत्ववादिनः। एवञ्च शब्दानित्यतावादिनः नैयायिकाः वैखर्या एव वाचकत्वम् अङ्गीकुर्वन्ति, शब्दनित्यतावादिनः मीमांसकाः ध्वनिरूपशब्दानामेव वाचकत्वम् अङ्गीकुर्वन्ति। वैयाकरणा अपि शब्दनित्यतावादिनः, परन्तु एते स्फोटात्मकं शब्दमेव वृत्त्याश्रयः इति मन्यन्ते। पुनः कथयामि भवताम् इतोपि स्पष्टतायै। शब्दानित्यतावादिनः नैयायिकाः इत्युक्ते तेषां मते शब्दाः अनित्याः, मीमांसकानां मते शब्दाः नित्याः, परन्तु ध्वनिरूपशब्दानामेव ते वाचकत्वं स्वीकुर्वन्ति। वैयाकरणानां मतेपि शब्दाः नित्याः भवन्ति, परन्तु एते स्फोटात्मकशब्दमेव वृत्त्याश्रयः इति मन्यन्ते इति भेदः। स्फोटविषये विस्तरेण विचारः स्फोटनिरूपणावसरे करिष्यते, अतः अत्र प्रकृतमनुसरामः। एतत् सर्वमपि मनसि निधाय वृत्तिर्नाम शक्तिः तन्निरूपणात् प्राक् नागेशः स्फोटभेदान् निरूपयति। एवञ्च स्फोटात्मकस्य शब्दस्य वृत्त्याश्रयत्वात् शक्तिनिरूपणं नाम वृत्तेः कश्चन भेदः। तस्मिन् प्रकरणे आरम्भे किमर्थं तस्य स्फोटस्य प्रस्तावः कृतः इति तत्र बीजमिदम् इति भवद्भिः स्पष्टम् अधुना ज्ञातम्। अधुना स्फोटस्य अष्टौ भेदाः भवन्ति, तन्निरूप्यते। यथा ग्रन्थे निरूपितं तस्यैव विवरणम् अत्र मया क्रियते। वर्णपदवाक्यभेदेन स्फोटः त्रिधा, तत्रापि जातिव्यक्तिभेदेन पुनः षोडा, अखण्डपदस्फोटः अखण्डवाक्यस्फोटश्चेति अष्टौ स्फोटाः। अस्य अयमाशयः। पदार्थविश्लेषणे मीमांसकाः जातेः प्राधान्यं मन्यन्ते, नैयायिकास्तु व्यक्तेः। जातिर्नाम सामान्यं सत्ता वा या अनेक व्यक्तिषु अनुगत धर्मेण समानरूपेण लभ्यमाना, यथा गोत्वम्। गोत्वं हि सामान्य रूपेण
सर्वासु गोव्यक्तिषु अनुगततया लभ्यते, अतः इयं जातिः नित्या निरवयवा च। एतद् विपरीततया व्यक्तिस्तु द्रव्यं पृथक् पृथक् रूपेण दृश्यमानः पदार्थः, यमाश्रित्य सोऽयम् इति व्यवहारः उपपद्यते। जातिशक्तिवादिनां मते शब्दो हि प्रथमं जातिं बोधयति, किन्तु जातिस्तावत् व्यक्त्याश्रयणं विना स्वतन्त्ररूपेण नैव तिष्ठति। यतो हि जातिव्यक्त्योः समवायसम्बन्धः, एतद्विना तत् न तिष्ठति। अतः जातिशक्तिवादिनां मते शब्दः प्रथमं जातिं बोधयति, किन्तु जातिस्तावत् व्यक्त्याश्रयणं विना स्वतन्त्ररूपेण नैव तिष्ठति। तेन जात्या सह व्यक्तेरपि बोधः पश्चात् शब्देनैव भवति। एतन्मते आकृतिरेव वाचिका वाच्या च। शब्दाकृतिर्वाचिका अर्थाकृतिर्वाच्या इति। व्यक्तिशक्तिवादिनां मते द्रव्यं शब्दस्य विषयः। तेषां मते शब्दाकृत्या अर्थाकृतिना एव ज्ञाप्यते। व्यक्तिशक्तिवादिनां मते द्रव्यं शब्दस्य विषयः। तेषां मते शब्दाकृत्या अर्थाकृतिः नैव ज्ञाप्यते, अपितु पृथक् पृथक् शब्देभ्यः पृथक् पृथक् अर्थानां बोधो जायते। व्यक्तिः शब्दार्थः इति स्वीकारे एव लिंगवचनादीनामपि भवति। व्यक्तौ जातेः अस्तित्वं तु अपरिहार्यरूपेण भवत्येव। तेन व्यक्तेः शब्दार्थत्वेन ग्रहणे व्यक्त्या सह जातेरपि बोधः शब्दात् भवत्येव। एवञ्च वर्णपदवाक्येभ्यः यदा वर्णपदवाक्याकृतीनां बोधो अभिमन्यते तासाम् अर्थबोधकत्वञ्च तदा वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोटश्चेति स्फोटस्य त्रयः जातिगतभेदाः भवन्ति। तथैव वर्णपदवाक्येभ्यः यदा वर्णपदवाक्यव्यक्तीनां बोधः भवति तासाम् अर्थबोधकत्वञ्च तदा वर्णव्यक्तिस्फोटः, पदव्यक्तिस्फोटः, वाक्यव्यक्तिस्फोटश्चेति त्रयः व्यक्तिगतभेदाः भवन्ति। अनया रीत्या स्फोटस्य षड्भेदाः निरूपिताः। इतोपि पदवाक्याश्रयणेन अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः इति समुच्चयेन अष्टौ प्रभेदाः स्फोटस्य सन्ति। सारल्येन प्रभेदज्ञानाय इत्थमपि संग्रहः वक्तुं शक्यते। वर्णस्फोटो द्विविधः, वर्णजातिस्फोटः, वर्णव्यक्तिस्फोटश्चेति। पदस्फोटः त्रिविधः, पदजातिस्फोटः, सखण्डपदव्यक्तिस्फोटः, अखण्डपदव्यक्तिस्फोटश्च। वाक्यस्फोटोऽपि त्रिविधः, वाक्यजातिस्फोटः, सखण्डवाक्यव्यक्तिस्फोटः, अखण्डवाक्यव्यक्तिस्फोटश्च। अत्र प्रतिपादितेषु अष्टसु वाक्यस्फोटस्य प्राधान्यं भवति। तद् अग्रिम प्रबन्धेन निरूप्यते। एवञ्च वाक्यस्फोटस्य प्राधान्यम् उपर्युक्तेषु स्फोटभेदेषु भवति तस्य मुख्यत्वात्। कुतः अस्य सर्वापेक्षया प्राधान्यं लोके इति चेत् लोके वाक्यस्फोटस्यैव अर्थबोधकत्वं, तेनैव अर्थपरिसमाप्तिश्च मन्यते। यतः लोके न वर्णः नापि पदं निराकांक्षरूपेण ज्ञानं जनयितुं समर्थम्। वाक्यं हि व्यवहारे शक्तिग्रहसाधनं, तस्मात् निराकांक्षरूपेण ज्ञानं तु वाक्यादेव भवितुमर्हति। तदित्थम् उदाहरणेन स्पष्टं भविष्यति। तथा हि केनचित् यदि केवलं क ख
इत्यादिकम् उच्चार्यते तर्हि केवलं ककारः खकारः अनेन प्रयुक्तः इति मात्रं बोधो भवति। ततः पुनः किम् इति आशंका तु नैव शाम्यति। एवमेव यदि गच्छति इति पदमात्र प्रयोगः क्रियते तर्हि कः गच्छति, कुत्र गच्छति, केन इत्याद्याकांक्षाः उपपद्यन्ते। यदा तु रामः यानेन ग्रामं गच्छति इति पूर्णं वाक्यं प्रयुज्यते तदा तु अर्थस्य समाप्तेः नान्या आकांक्षा तत्र उदेति। अनेन उदाहरणेन स्पष्टं जातं यत् लोके वाक्येनैव अर्थावबोधः अर्थस्य परिसमाप्तिश्च जायते। तत्र किं नाम वाक्यम् इति जिज्ञासा शमनाय न्यायभाष्यकारोक्तं वाक्यलक्षणं कथयति ग्रन्थकारः पदसमूहो वाक्यम् अर्थसमाप्तौ इति। अत्र समर्थम् इति योजनीयम्। पदसमूहो वाक्यम् अर्थसमाप्तौ समर्थम् इति संपूर्णं वाक्यलक्षणं फलितम्। एवञ्च पदसमूहः अर्थसमाप्तौ समर्थं वाक्यमिति लक्षणम्। अस्य तु अयमर्थः पदानां सुप्तिङन्तानां विभक्त्यन्तानां शब्दानां सः समूहः नाम समुच्चयः वाक्यं भवितुमर्हति यः अर्थस्य अभिप्रायस्य परिसमाप्तौ सति निराकांक्षत्वेन अर्थावबोधे समर्थः भवति। अत्र प्रश्नः भवति यदि अखण्डात् समस्ताद् वाक्यात् बोधः जायते चेत् कथं तत्र पदानां प्रकृतिप्रत्ययानां च प्रतीतिः पृथक्तया भवति इति। अस्य प्रश्नस्य इदमुत्तरं यद्यपि पदसमूहो वाक्यमर्थपरिसमाप्तौ समर्थम् इति वाक्यलक्षणेन समुदितस्य वाक्यस्यैव अर्थावबोधकत्वं वर्तते तथापि प्रतिवाक्यं समेषामपि संकेतग्रहः नाम वाच्यवाचकरूपसम्बन्धज्ञानं न संभवति। एवमेव निराकांक्षज्ञान साधनभूत वाक्यान्वाख्यानम् अपि सरलया रीत्या न संभवति। यतः वाक्यान्वाख्यानपक्षे समुदितस्य वाक्यस्यैव अर्थपरिकल्पनं तस्मात् जायमानबोधस्य वा परिकल्पनं क्रियते तत्तु सर्वेषां न सुकरम्। अतः प्रकृतवाक्ये पदानां विभागः पदेषु प्रकृतिप्रत्ययविभागश्च कल्प्यते। एवं कल्पिताभ्याम् अन्वयव्यतिरेकाभ्यां तत्तदर्थविभागं शब्दमात्रविषयं परिकल्पयन्ति स्म आचार्याः। तस्मादेव वाक्ये अवास्तविकानां पदानां पदेषु प्रकृतिप्रत्ययानां च पृथक् पृथक् प्रतीतिः भवति। तत्सत्त्वे तत्सत्त्वम् अन्वयः तदभावे तदभावो व्यतिरेकः इत्युच्यते। यथा घटशब्दसत्त्वे कम्बुग्रीवादिमदर्थस्य प्रतीतिः घटशब्दाभावे तु न। एवमेव घटमित्यत्र अम् इति सत्त्वे कर्मत्वस्य प्रतीतिः तदभावे तु न इति कल्पनया अर्थसंयोजना क्रियते शास्त्रे। अयं सर्वोऽपि विभागः शास्त्रप्रक्रिया निर्वाहाय कल्पितः अवास्तविकः इत्यर्थः। यतः अस्माकं वैयाकरणानां मते सर्वे शब्दाः नित्याः इति परमसिद्धान्तः। एतादृशविभागस्य सत्त्वे तु अस्माकं परमसिद्धान्ते शब्दनित्यतायाः हानिप्रसङ्गः। तस्मात् केवलं लौकिकप्रक्रियानिर्वाहाय शास्त्रे एतादृशरीत्या अन्वयव्यतिरेकेण विभागः प्रकृतिप्रत्ययादीनां कल्पितः। अधुना एवं सति यदा वाक्यस्फोटेनैव अर्थसमाप्तिः इत्यादिकं निरूपितं तर्हि वर्णस्फोटस्य का वा आवश्यकता इत्युक्ते तदेव अधुना निरूप्यते विस्तरेण। एतावता ज्ञातं भवद्भिः यत् वाक्यस्फोटः लोके अर्थावबोधकः, अतः स एव नित्यः मुख्यश्च। तथापि
शास्त्र प्रक्रिया निर्वाहाय वर्णस्फोटो नाम पदावयव स्फोटोपि प्रकृति प्रत्यय संबद्धः अवश्यमेव स्वीकर्तव्यः। वर्णस्फोट शब्दस्य अयम् आशयः यत् पदावयवत्वेन प्रकल्पिताः प्रकृति प्रत्ययाः तद्दतर्थवाचकाः भवन्ति। यथा भवति इत्यत्र भू इति प्रकृतेः सत्तायाम् अर्थे तिप् प्रत्ययस्य कर्तरि शक्तेः बोधेन प्रकृति प्रत्ययोरेव वाचकत्वम्, न तु प्रत्येकं वर्णस्य। वर्णानां तु अनर्थक्यमेव। तेन वर्णशब्देन अत्र पदावयवः प्रकृति प्रत्ययरूपः एव स्वीक्रियते। पदावयवानां विभागः काल्पनिकः इति पूर्वमेव निरूपितं। तेन उपसर्गाः प्रादयः क्रियायोगे निपाताः चादयोसत्वे धातवो भूवादयः एवं विधीयमानाः तत्तत् प्रत्ययाः इत्येवं सर्वोपि विभागः काल्पनिकः न तु वास्तविकः। एवमेव स्थानित्वेन सम्मताः लकारादयः तेषां स्थाने आदेशत्वेन जायमानाः तिवादि प्रत्ययाः काल्पनिकाः एव। स्थान्यादेशयोर्मध्ये स्थानित्वेन अभिमतानां लकारादीनां कल्पिताः अर्थाः शास्त्रकारैः कंठरवेणैव उक्ताः। यथा लक्कर्मणि च भावे च कर्मकेभ्य इत्यादि सूत्रम्। तत्र आदेशानां तिबादीनां तु स्थानिनां लादीनां ये अर्थाः तेषाम् अर्थानाम् अभिधान सामर्थ्यात् आदेशता सिद्ध्यति इति स्थाने अंतरतमे इति सूत्रभाष्यात् लभ्यते। तत्र यदुच्चारण प्रसंगे यदुच्यते तत् तदर्थं बोधयति इत्युक्तम्। यथा दन्तस्य स्थाने ददादेशः इति। अनया रीत्या स्पष्टं यत् स्थानीनां वाचकत्वम् उत आदेशानाम् इति सर्वोपि विचारः निष्फल एव। अत्र इदं ज्ञातव्यं जागरूकतया। मीमांसकाः हि वर्णानां वाचकत्वम् अङ्गीकुर्वन्ति। नैयायिकाः स्थानिनां लादीनामेव वाचकत्वं मन्यन्ते। प्राचीनवैयाकरणास्तावद् आदेशानां तिबादीनां वाचकत्वं मन्यन्ते, यतः तेषामेव व्यवहारयोग्यत्वं दृश्यते। परमलघुमञ्जूषाकारस्तु स्थान्यादेशयोः उभयोरपि कल्पितवाचकत्वम् इत्युक्त्वा अयं विचारः एव निष्फलः इत्याशयं प्रकटीकरोति। यतः कल्पितवाचकत्वं स्थान्यादेशयोः उभयोरपि तुल्यम्। मुख्यं वाचकत्वं तु कल्पनया बोधितसमुदाय रूपे पदे वाक्ये वा भवति। यतो लोके पदात् वाक्यात् वा अर्थस्य बोधः भवति सर्वेषाम्। अत्र प्रश्नः क्रियते यत् पाणिनीयव्याकरणे अस्तेर्भूः इत्यनुशासनेन अस् इति स्थानी भू इत्यादेशः इति मत्वा असधातोः लिट्लकारे बभूव इत्यादि रूपाणि साधितानि। आपिशलि व्याकरणे तु भू इति स्थानी अस् इति आदेशः इति मत्वा आसीद् इत्यादि रूपाणि साध्यन्ते। तर्हि व्याकरणभेदात् स्थान्यादेशयोः भेदे कथं वा तेषां वाचकत्वनिर्णयः कर्तव्यः। यतः पाणिनीयव्याकरणे अस् इति स्थानी भू इत्यादेशः, आपिशलि व्याकरणे तु भू इति स्थानी अस् इति आदेशः। तर्हि स्थान्यादेशयोर्भेदे वाचकत्वनिर्णये संशयः भवति इत्याशयः प्रश्नस्य। अत्र इदं समाधानं यथा देशभेदात् लिपिभेदो जायते न तु पदार्थः भिद्यते तावता, तथैव व्याकरणभेदात् स्थान्यादेशभेदो जायते। तेन प्रक्रियायामेव भेदः न तु लक्ष्ये नाम शब्दरूपे, अतः न कापि क्षतिः।
ये एते स्थान्यादयः ते लक्ष्यस्य साध्यस्य वा सिद्धये प्रकल्पिताः उपायाः अनिश्चिताः एव। तत्र न कोऽपि निर्बन्धः। यथोक्तं वाक्यपदीये उपेय प्रतिपत्त्यर्थाः उपायाः अव्यवस्थिताः, अर्थात् उपेयस्य साध्यस्य प्रतिपत्त्यर्थाः ज्ञानार्थाः उपायाः नाम साधनभूताः स्थान्यादयः अव्यवस्थिताः अनिश्चिताः इति। अनया रीत्या सर्वोपि प्रकृतिप्रत्ययविभागः कल्पितः इत्येतत् सर्वम् एतावता प्रबन्धेन निरूपितम्। स्फोटपरिचयश्च भवतां जात एव। एतावता प्रबन्धेन विस्तरेण यन्निरूपितं यत् प्रतिपादितं भवतां पुरस्तात् तत्सर्वम् अधुना संग्रहेण पुनः उच्यते। तेन भवताम् अग्रे स्मरणाय सौकर्यं भविष्यति। तत्र इत्थं तत्र विषयसंग्रहः। मंगलपद्यविचारे मंगलाचरणस्य आवश्यकता, मंगलाचरणे प्रमाणं, मंगलाचरणेन अनुबन्धचतुष्टयज्ञानम् इत्येतत् सर्वं तत्र ज्ञातम्। तन्मध्ये मंगलपद्ये ग्रन्थकारेण स्वनामग्रहणं कृतं, तत्र धर्मशास्त्रविरोधः, पुनः धर्मशास्त्रे एव तदपवादभूतवचनेन तस्य दोषस्य निराकरणं, ततः ग्रन्थपरिचयः, तद्वैशिष्ट्यम् इत्येते अंशाः प्रस्तुताः। तदुत्तरं स्फोटपरिचये शक्तिनिरूपणं नामक प्रकरणे आदौ किमर्थं स्फोटस्य प्रस्तावः। यतो हि स्फोटस्य परिचयः यदा अस्माभिः आरब्धः तत्र तदानीं सूचितं शक्तिनिरूपणं नामकं प्रकरणं हि प्रथमं प्रकरणं भवति अस्मिन् ग्रन्थे, परन्तु तस्य स्फोटस्य 8 भेदाः इति कृत्वा प्रकरणारम्भः कृतः ग्रन्थकारेण। तत्र वृत्त्याश्रयत्वात् शब्दस्य नाम स्फोटस्य स्फोटात्मकः शब्द एव वृत्त्याश्रयः इति कृत्वा स्फोटस्य प्रथमं प्रस्तावः इति एतत् सर्वं तत्र निरूपितं। ततः स्फोटस्य 8 भेदाः, तद्धि वर्णपदवाक्यभेदेन स्फोटः 3, तत्रापि जातिव्यक्तिभेदेन पुनः 16, अखण्डपदस्फोटः अखण्डवाक्यस्फोटः इति संकलनेन 8 भवन्ति इति निरूपितम्। येषु 8 भेदेषु सत्स्वपि वाक्यस्फोटः एव मुख्यः नित्यश्च, अन्ये तु अनित्याः वाक्ये पदानि प्रविभज्य पदेषु च प्रकृतिप्रत्ययांश्च प्रविभज्य शास्त्रमात्र विषयाः कल्पिताः इति प्रतिपादितम्। तत्रापि शास्त्रप्रक्रिया निर्वाहाय पदावयवरूपवर्णस्फोटः आवश्यकः इति निरूप्य स्थानिनां लादिनां वाचकत्वम् उत आदेशानां तिबादीनाम् इत्यत्र नैयायिकादीनां मतं संक्षेपेण प्रदर्श्य कल्पितानां स्थान्यादेशानाम् उभयेषामपि वाचकत्वं स्वीक्रियते ग्रन्थकारेण। मुख्यं वाचकत्वं तु कल्पनाबोधितसमुदायरूपे पदे वा वाक्ये एव, लोके ततः एव अर्थबोधात्। एवञ्च इयं सर्वापि प्रकृतिप्रत्ययरूप प्रकल्पना अवास्तविकी साध्यज्ञानाय कृता इति स्पष्टीकृतम्। एतावता अयं पाठः समाप्तः। शुभं भवतु।